पुस्तकं सनातनधर्मस्य साधना ग्रंथेषु तत्वविवेचनपूर्वं तत्वविवेचन प्रकार प्रदर्शक एवं लघुग्रन्थः। यद्यपि अस्य संरचना लघु अस्ति तथापि तत्र ये विषयाः उपनिबद्धाः सन्ति ते विषयाः गूढतमाः सन्ति। यद्यपि वेदान्तस्य अद्वैतसिद्धान्तस्य प्रचारकेन शंकराचार्येण अस्य रचना विहिता वर्तते, तथापि सर्वे सिद्धान्तवादिनः अस्य ग्रन्थस्य अनिवार्यरूपेण अध्ययनं कुर्वन्ति अधुना। अतः अयं ग्रन्थः न केवलम् एकस्य सिद्धान्तस्य प्रतिपादकः, अपितु सर्ववेदान्तसिद्धान्तस्य पोषकः। वेदान्ते एकस्य ब्रह्मणः प्राप्तौ अथवा साक्षात्कारे एव साधकानां कालः यापितः भवति। तत् प्राप्त्यर्थम् एव तेषां प्रयत्नः अहर्निशं प्रचलति। तस्य कृते उपायाः केन उपायेन खलु भवसागरे निमज्जमानः जीवः परब्रह्माणम् अधिगच्छेत्। कीदृशाः अंशाः तेन साधकेन अवलम्बनीयाः भवेयुः तेषां विषये, जगतः विषये, जीवविषये, अहङ्कारविषये, तथा च अत्र प्रकृतौ विद्यमानानां तत्त्वानां विषये अपि अत्र भगवता शंकराचार्येण प्रोक्तं। स्थूलं शरीरं कथं निर्मितं, सूक्ष्मशरीरं किं, ज्ञानं किम्, अज्ञानं किं, माया का अस्ति, आत्मा कः अस्ति, एषु विषयेषु अत्र सूक्ष्मरूपेण विचारः विहितः। आत्म आत्मनिग्रह विषये परामर्शः, बंधन विषये जिज्ञासा, बंधनं किं, कथं च बन्धनस्य निराकरणं भवति, एषु विषयेषु परिचर्चां कृत्वा पुनः अग्रे मोक्षविषये चिन्तनं विहितम् अस्ति। जीवस्य अन्तिमलक्ष्यं किं भवति, मोक्षं। यदि कश्चित् मुमुक्षु नास्ति चेत् तस्य कृते अस्य ग्रन्थाध्ययन अवसरः उपलब्धः अस्ति चेदपि तद् कालयापनमात्रं भवति। मुमुक्षा नास्ति चेत् स वेदान्तं न पठेत्। यः फलाकाङ्क्षी अस्ति, ये संसारे एव किमपि वाञ्छति, ऐश्वर्यं वाञ्छति, भोगं वाञ्छति, प्रसिद्धिं वाञ्छति, अर्थं वाञ्छति, स तु लौकिककार्येषु संलग्नः भवेत्। तस्य कृते विवेकचूडामणि, भगवद्गीता, भजगोविन्दं किमपि कर्तुं न शक्नोति। यः मुमुक्षु अस्ति तस्य कृते इमे ग्रन्थाः मार्गदर्शकाः भवन्ति। समीचीनं। कीदृशः ग्राहकः, कीदृशः साधकः, कस्मिन् क्षेत्रे सः संलग्नः, तस्य जीवनस्य परमोद्देश्यं किम् इति विषये विचार्य ब्रह्म, आत्मा, ब्रह्म जगतो ऐक्यं, ब्रह्म निरूपणं तथा च तत्त्वमसि इति महावाक्यस्य विचारपर्यन्तम् अस्य ग्रन्थस्य क्रमेण शृङ्खला वहति। अतः अद्य आरभ्य वयं पूर्ववत् यथा भगवद्गीता अस्माभिः अधीता, यथा भजगोविन्दं पठितं, तथैव अयं ग्रन्थः विचार्यते। सहजरूपेण उत्तरोत्तरम् अध्ययनं भवद्भिः कर्तव्यं।
सर्ववेदांत सिद्धांत गोचरं तम गोचरं गोविंदं परमानंदं सद्गुरुं प्रणतोष्म्यहं गोविंदं परमानंदं सद्गुरुं प्रणतोष्म्यहं सर्व वेदांत सिद्धांत गोचरम। वेदांत सर्व वेदांत शब्द अत्र प्रयुक्तः। अत्र तु मुख्य अस्तु सद्गुरुम् अहं सद्गुरुं प्रणतः अस्मि। मुख्य वाक्यं किम्? अहम् इति पदेन का उच्यते? अहम् इति ग्रन्थकर्ता भगवान् शङ्करः। अहं पदेन अहं ग्रन्थकर्ता भगवान् शङ्करः सद्गुरुं मदीयं सद्गुरुं वा जगद्गुरुं वा भवेत् परमात्मानं मदीयं सद्गुरुं गोविंद भगवत्पादं वा कृष्णं वन्दे जगद्गुरुं इति रीत्या सर्वेषां सद्गुरुः स्वयं परब्रह्म परमात्मा वासुदेवः इति श्रीकृष्णः वा तं प्रणतः अस्मि। तं गुरुम् अहं नमामि। प्रणतः अस्मि श्रद्धापूर्वकं नमामि इति। ईदृशं तं सद्गुरुम् यद्यपि सद्गुरु अगोचरः अस्ति। गोचर माने गो शब्देन इंद्रियाणां बोधः भवति। इंद्रियैः यस्य गुरोः विषये अवगन्तुं नैव पार्यते तथा च परब्रह्मण विषये अपि नैव पार्यते। यः अपि अस्माभिः विचारः विहितः गुरुब्रह्मणोर्मध्ये अभेदत्वम्। अत्र अस्माकं परम्परायाम् आचार्यपरम्परायां गुरुब्रह्मणोः अभेदत्वं स्वीक्रियते। गुरुतत्त्वविषये अपि इन्द्रियैः नैवावगन्तुं पार्यते तथा च ब्रह्मणविषये अपि नैव अवगन्तुं शक्यते। अतः सः गुरुः सः तत् ब्रह्म अगोचर अस्ति। इन्द्रियस्य विषय नास्ति। यद्यपि स इन्द्रियस्य विषय नास्ति, इन्द्रियातीतः नास्ति, इन्द्रियातीतः अस्ति, इन्द्रियस्य साक्षात्कार विषय नास्ति, तथापि सर्ववेदांत सिद्धांत द्वारा सः गोचरः भवति। वेदान्तवाक्यैः इति कथनेन उपनिषद्वाक्यैः तेषां वाक्यानां वारं वारं विचारेण तस्य गुरोः विषये, तस्य ब्रह्मण विषये, तस्य प्रभुता विषये, तस्य अनन्तता विषये, तस्य वैपुल्य विषये, तस्य करुणा विषये, तस्य लीला विषये साधकः ज्ञातुं शक्नोति। कथं स ज्ञातुं शक्नोति? तत्र भगवद्गीतायां 10मध्ये विभूतियोगे भगवान् स्वयं उवाच। किमुवाच? ज्ञानदीपेन भास्वता अस्ति न वा तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। यः वारं वारं प्रतिदिनम् अहर्निशं वेदान्तवाक्यानां विचारं कुर्वाणः तस्य बुद्धिः यदा निर्मला भवति तत्र बुद्धौ विद्यमानानां किल्बिषाणां समस्तानाम् अपि अन्तः भवति। स गतकिल्बिषः विगतरागः नष्टदोषः
प्रसन्नचित्तश्च साधकः तदा भूति तदा तद अगोचरमपि सिद्धान्तवाक्यैः भगवद्कृपया गोचरं भवतीति ज्ञानविषयं भवतीति इति अस्य वाक्यस्य तात्पर्यम्। स्पष्टम्? यद्यपि मद्बुद्ध्या जीवबुद्ध्या, मद्बुद्ध्या नाम अहं शब्दस्य कोऽर्थः? अहङ्कारः। जीवबुद्ध्या तस्य विषये कदापि आकलयितुं नैव शक्यते, नैव शक्यते स्म, नैव शक्यते अधुना, भविष्यति अपि जीवेन तद्विषये ज्ञातुं न शक्यते। परन्तु यदि स्वयमेव परमात्मा श्रीकृष्ण एव बुद्धौ आगत्य उपविशति, बुद्धौ आगत्य तिष्ठति, अथवा सद्बुद्धिं स एव प्रददाति चेत् तया धृत्या तया बुद्ध्या तया अनुकम्पया सः खलु तुच्छजीवः तं परब्रह्माणम् अवाप्तुं शक्नोति। अतः तादृशं यद्यपि अगोचरं तथापि सर्ववेदांत सिद्धांत द्वारा गोचरं तादृशं सद्गुरुं, सद्गुरुं, सद्गुरु नाम तत्र स्थूलरूपेण लौकिकरूपेण शङ्कराचार्यस्य गुरुः कः अस्ति? गोविंद भगवत्पादः। तत्र भज गोविन्दस्य अध्ययने एव तत्र गोविन्द शब्दस्य प्रयोगः विहितः। गोविन्द गुरुर्नाम, तत्र गुरुं पुरस्कृत्य एव सर्वे विचाराः भवन्ति स्म पूर्वं। स्वविषये कदापि आचार्याः किमपि नोद्घोषयन्ति। तत्र व्याकरणादिशास्त्रेषु अपि वयं दृष्टवन्तः। पाणिनि कं चिन्तयति? माहेश्वरं चिन्तयति। स्वस्य सूत्राणि अपि माहेश्वरसूत्राणि इति च उद्घोषयति। सर्वे आचार्याः तत्र समर्पणभावेन स्वविषयं प्रकटयन्ति, उद्घोषयन्ति, छात्रान् बोधयन्ति। तेन अहङ्कारस्य नाशः भवति। यः नष्टाहङ्कारः साधकः एव तत्त्वमार्गे सहजतया यात्रां कर्तुं शक्नोति। तादृशं तम् अगोचरं, तम् अगोचरं परमात्मानं सर्ववेदांत सिद्धांत द्वारा गोचरं कं गोविंदम, गोविंदम, गोविंद शब्दस्य गुरु अर्थः, गोविंद शब्दस्य परमात्मा इति अर्थः। अर्थात् द्वयमपि अत्र भवति। परमानन्दं कीदृशं? परमानन्दं, परमानन्दस्य यः स्वरूपः अस्ति तं परमानन्दस्वरूपं। तत्र संसारे भवति पदार्थेषु तत्र आनन्दत्वं भवति, आनन्दत्वं पदार्थेषु न भवति। किमर्थं? नष्टत्वात्, पदार्थानां नाशशीलत्वात्। पदार्थानि सर्वाण्यपि किं भवन्ति? नष्टानि भवन्ति। अतः तेभ्यः पदार्थेभ्यः कदापि आनन्दस्य प्राप्तिर्नैव जायते। तत्र सुखं वा दुःखं वा भवति। सुखदुःखयोः संयोगः पदार्थेषु भवति। पदार्थोपलब्धौ सुखानुभवः, पदार्थहानौ दुःखानुभूतिः। न वा? किमपि प्राप्नुमश्चेत् तत्र जीवः हृष्यति, तुष्यति, मोदमानः भवति। तस्य नाशे किं भवति? स पुनः दुःखितः भवति, स म्लायते, स खिन्नचित्तः भवति। अतः वस्तु द्रव्यं कदापि आनन्दविषयं नैव भवितुं शक्नोति। आनन्दविषयस्तु ब्रह्म एव, ज्ञानम् एव, आत्मज्ञानम् एव आनन्दविषयः। तादृशं परमानन्ददातारं मदीयं सद्गुरुं, मदीयम् उपास्यं, मदीयम् उपास्यविषयं परमात्मानं तत्पदेन निर्दिश्यमानं, तत्पदेन निर्दिश्यमानं ब्रह्माख्यं, परब्रह्माख्यं भक्तैः भावुकैः रसिकैः गोविंदपदेन उच्यमानं।
यह वेदान्तस्य चिन्तकैः अनिर्वचनीयवादिभिः अनिर्वचनीयम् अगोचरम् इत्यादिभिः पदैः स्तूयमानम् साधकैः प्रह्लाद नारद इत्यादिभिः कृष्ण इति पदेन पूज्यमानं तादृशं परमात्माख्यं परब्रह्माणं परमात्मानं गोविन्दम् अहं प्रणतः अस्मि। तर्हि प्रणतः अस्मि इति कृत्वा एतत् मङ्गलं कीदृशं जातं? नमस्कारात्मकम् इदं मङ्गलाचरणम्। मङ्गलं कतिविधं भवति? मङ्गलं त्रिविधं भवति। आशीर्वाद नमस्कार वस्तुनिर्देशनात्मकम्। अत्र भगवन्तं परमात्मानं नत्वा एव विचारः आरब्धः अस्ति इति कृत्वा नमस्कारात्मकं मङ्गलाचरणम् एतदस्ति। यत् अगोचरम् अस्ति तत् अहं नमामि इति कृत्वा अगोचरशब्दस्य निर्देशः अपि अस्ति तत्र मङ्गलाचरणे। तत्र वस्तुनिर्देशनं ब्रह्मवस्तुनः निर्देशनम् अपि अत्र अस्ति। इति कारणेन अत्र वस्तुनिर्देशनात्मकं मङ्गलाचरणम् इति वक्तुं शक्यते न वा? यथा अहं गोविन्दं नमामि तथा भवन्तः छात्राः अध्येतारः श्रोतारः अपि तस्य शरणं गच्छन्तु इति तत्र आशीर्भावः न वा? अहं येन मार्गेण अग्रे गतः तेनैव मार्गेण तेनैव पथा तेनैव वर्त्मना भवन्तः अपि आगच्छन्तु साधकाः, अनन्तरं भवतां समेषां कल्याणं भवति इति तत्र मार्गनिर्देशनपूर्वकम् आशीर्वचनम् अपि अत्र अस्मिन् श्लोके अस्ति परोक्षरूपेण न वा? अहं प्रणमामिश्चेत् यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते इत्यनुसारम्। शङ्करः गोविन्दं प्रणतः नमति चेत् वयं किं कुर्मः? वयमपि तथैव कुर्मः। ज्येष्ठाः श्रेष्ठाः प्रेष्ठाः यत् कुर्वन्ति यदाचरन्ति तस्य आचरणम् अन्ये कुर्वन्ति न वा? स यत् प्रमाणं कुरुते तस्य अतः तस्य भगवतः शङ्करस्य वयम् अनुगामिनः भवेम इति तत्र आशीर्भावः अपि अत्र पद्ये अस्मिन् श्लोके व्यञ्जनारूपेण अस्ति इति व्यञ्जनारूपेण अस्ति। तत्र लक्ष्यार्थे एक एव अर्थः मुख्यः भवति।